श्रीराम तारक मन्त्रर पूजा विधि वस्त्र शुद्धि मन्त्र। ॐ अपवित्रः पवित्रो वा सर्वावस्थां गणेऽपि यः स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरः शुचि वा। आसन विधान गोमयेन शुद्धमृदा भूमिमावै प्रलेपयेत् कृष्णार्जुनं कुशासनमासनं परिकल्पयेत्। आसन मन्त्र। ॐ भूर्भुवः स्वः कूर्माय नमः। आसन शुद्धि करिबा मन्त्र। ॐ पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वञ्च धारया मां देवी पवित्र कुरु चासनम्। तिलकधारणा मन्त्र। ॐ ललाटे केशवं ध्यायेन्नारायणमहोदरे वक्षःस्थले माधवश्च गोविन्दकण्ठकुहरे विष्णु च दक्षिणे कुखैस्तद्बाहौ मधुसूदनं त्रिविक्रमं कन्धरायं वामनं वामपार्श्वे। मालाधारण मन्त्र। तुलसिकां सम्भूते माळे विष्णुजनप्रिये बिभर्मि त्वामहं कण्ठे कुसुमं रामवल्लभ। यथा त्वं वल्लभा विष्णो नित्यविष्णुजने प्रिये तथा मां कुरु देवेशि नित्यं विष्णुजनप्रियं। स्नानायाउविधि। दक्षिणे रेचयेद्वायुर्वामेन पूरितोदरं कुम्भेन न धारयेन्नित्यं प्राणायामं विदुर्बला पीडयेत् दक्षिणानाडीमङ्गुष्ठेन तथातरम्। कनिष्ठानासिकाभ्यां च मध्यमां तर्जनीं त्यजेत्। प्राणप्रतिष्ठा मन्त्र। ॐ आं ह्रीं त्रौं जं रं ळं वं सं शं हं सः सोऽहं मम प्राणा इह तिष्ठन्तु स्वाहा। ॐ आं त्रि ऐं जं रं ळं वं सं शं हं सः सोऽहं मम जीव इह स्थित स्वाहा। ॐ आं ह्लीं औं जं रं ळं सं शं हं सः सोऽहं मम सर्वेन्द्रियाणि मनस्त्वक्चक्षुः श्रोत्रजिह्वा घ्राणप्राणपादपायुसंस्यानि देवागत्य सुखं चिर तिष्ठन्तु स्वाहा। ॐ दशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। उत्थापन मन्त्र। उत्तिष्ठोत्तिष्ठ भद्रं ते उत्तिष्ठ जगदीश्वर तयि उत्थीयमाने तु भत्थितं भुवनत्रयम्। उत्तिष्ठोत्तिष्ठ श्रीराम उत्तिष्ठ जानकीपते उत्तिष्ठ कमलाकान्तं त्रैलोक्य मंगल कुरु। आवाहन वा स्वागतं मन्त्र। स्वागतं मन्त्र। आगच्छ भगवान् विष्णु स्वस्थानर परमेश्वर अहं पूजां करिष्यामि सदा त्वसम्मुखो भव। आसन प्रदान मन्त्र। सिंहासन सुवर्णस्य नानारत्नप्रशोभिते अनन्तफणपत्रस्य उपविशासने प्रभो। पाद्यमन्त्र। सर्वौषधि समायुक्तं गन्धपुष्पादिवासिचं पाद्यगृहाण देवेश भक्तानुग्रहकारक। अर्घ्यमन्त्र। शङ्खतेयं समानीत्यं तुलसीदर्धसंयुक्तम् अर्घ्यगृहाण देवेश प्रीत्यर्थं मे सर्वदा। मधुपर्कमन्त्र। दधिदुग्धमधुसर्पिः शर्करा च तथा प्रभो समर्पयामि देवेश प्रीत्यर्थं प्रतिगृह्यतां। स्नानमन्त्र। गङ्गा सरस्वती तापी पयोष्णी नर्मदा कना तज्जलैः स्नापितो देवरो न शान्ति कुरुष्व मे। वस्त्रमन्त्र। सीतावातास्नो संत्राणं परलज्जानिवारणं शुभेशां धारित्य यस्माद्वाससि प्रतिगृह्यताम्। यज्ञोपवीतमन्त्र ब्रह्मणां निर्मितं सूत्रं विष्णुग्रन्थिसमन्वितम् इदं यज्ञोपवीतं च गृहाणं भक्तवत्सलभूषणमन्त्र किरीटं कुण्डलहारं कङ्कणं गदनूपुरं नानारत्नमयतुङ्गे भूषणं प्रतिगृहाणं सुगन्धमन्त्र मलयाचलसम्भूतं शीतमानन्दवर्धनम् काश्चीरघनसारढ्यं चन्दन प्रतिगृहातं पुष्पमन्त्र नानाविधानि पुष्पाणि ऋतुकाले भवानि च मयार्पितानि सर्वाणि पूजार्थं प्रतिगृह्यतां। तुलसीमन्त्र युग्मपत्रेण संयुक्ता मञ्जरीमध्यसंस्थिरा ददामि राम प्रीत्यर्थ गृहाण जगदीश्वरम्। दीपमन्त्र घृतवतीं समायुक्त तथा कर्पूरसंयुक्तं दीपं गृहाण देवेश त्रैलोक्यतिमिरापह। धूममन्त्र वनस्पतिरसहोभूतं गन्धाढ्यो गन्ध उत्तमः आघ्रयेः सर्वदेवानां धूपै प्रतिगृह्यतां। नैवेद्यमन्त्र अर्णं चतुर्विधस्वादुरसैः षड्भिः समन्वितं भक्ष्यभोज्यसमायुक्तं नैवेद्य प्रतिगृह्यताम्। ओम विष्णु ओम विष्णु ओम। तीन थरक आचमन करिव। जल प्रदान मंत्र गंगादि सर्वतीर्थानां सुगन्धाह्य सुनिर्मलं पानार्थमुदक पुण्यं गृहाण जगदीश्वर जगदीश्वर। ताम्बूल मंत्र नागवल्लीदलं दिव्यं चूर्ण खदिरसंयुक्तं वनत्र सारभ्यकृत स्यात् ताम्बूल प्रतिगृह्यताम्। आरती मंत्र सुदीप्तं घृत कर्पूरपूरितं सप्तवर्तिनमार्तिकं देवदेवेश संगृहणि मयार्पितं। प्रार्थना पुष्पाञ्जलि मंत्र जन्मया भक्ता योगेन पत्रं पुष्पं फलं जला निवेदितं च नैवेद्यं तद्गृहणानुकम्पया आवृतां मृदुपुष्पाणां वनस्पतिरसायतां पुष्पाञ्जलिग्रहं यज्ञ संगृह्यतां कृपानिधि। अपराधक्षमापनमन्त्र उपचारैः समस्तैस्तु जन्मया पूजनं कृतं तत्सर्वं पूर्णतां यातु हयपराधं क्षम क्षमे। प्रदक्षिण मंत्र जानीवानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिण पदे पदे। साष्टांग करिबा मंत्र त्राहि मां पापिनं घोरं धर्माचार विवर्जितम्। नमस्कार देवेन संसारार्णवपातिनं साष्टांग प्रणाम करी परि ध्यान पूर्व परि करिव। चरण सेवा मंत्र तत्छाया सुप्तो विष्णु लक्ष्मीश्चरण सेविनी प्रणमंत्र सुरः सर्वब्रह्मा भृगुश्च भृगुण्ठ नारदः। विसर्जन मंत्र मंत्रहीनं क्रियाहीनं भक्तिहीनं परात्परं यत् पूजितं मया देव परिपूर्णं तदस्तु मे। आवाहन न जानामि न जानामि विसर्जन पूजा चैव न जानामि त्वं गतिः परमेश्वर इति श्रीराम तारकमन्त्र पूजा समाप्तम्।